ओम नमो भगवते वासुदेवाय। अष्टम स्कन्धः अथ चतुर्थोऽध्यायः। श्रीशुक उवाच तदा देवर्षि गन्धर्वा ब्रह्मेशान पुरोगमाः मुमुचुः कुसुमासारं संसन्तः कर्म तद्धरेः नेदुर्दुन्दुभयो दिव्या गन्धर्वा नृतुर्जगुः ऋषयश्चारणाः सिद्धास्तुष्टुवुः पुरुषोत्तमम् योऽसौ ग्राहः स वै सद्यः परमाश्चर्यरूपधृक् मुक्तो देवलशापेन हुहुर्गन्धर्वसत्तमः प्रणम्य शिरसाधीश मुत्तमश्लोकमव्ययम् अगायत यशोधाम कीर्तन्यगुणसत्कथाम् सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्य तं लोकस्य पश्यतो लोकं स्वमगान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शात् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः स वै पूर्वमभूद् राजा पाण्ड्यो द्रविडसत्तमः इन्द्रद्युम्न इति ख्यातो विष्णुव्रतपरायणः स एकदाराधनकाल आत्मवान् गृहीतमौनाव्रत ईश्वरं हरिं जटाधरस्तापस आप्लुतोच्युतं समर्चयामास कुलाचलाश्रमः यदृच्छया तत्र महायशा मुनिः समागमच्छेष्य गणैः परिश्रितः तं वीक्ष्य तूष्णीमकृतार्हणादिकं रहस्युपासीनमृषिश्चुकोपः तस्मा इमं शापमदादसाधु रयं दुरात्मा कृतबुद्धिरद्य विप्रावमन्ता विशतां तमोन्धं यथा गजहस्तब्धमतिः स एव। श्रीशुक उवाच एवं सप्त्वा गतो गस्त्यो भगवान् नृपसानुगः इन्द्रद्युम्नोऽपि राजर्षिर्दिष्टं तदुपधारयन् आपन्नः कौञ्जरीं योनिमात्मस्मृतिविनाशिनीं हर्यर्चनानुभावेन यद्गजत्वेऽप्यनुस्मृतिः एवं विमोक्ष्य गजयूथपमाब्जनाभस्तेनापि पार्षदगतिं गमितेन युक्तः गन्धर्वसिद्धविबुधैरुपगीयमान कर्माद्भुतं स्वभवनं गरुडासनुगात् एतन्महाराज तवेरितो मया कृष्णानुभावो गजराजमोक्षणं स्वर्ग्यं यशास्यं
कलिकल्मषापहं दुःस्वप्ननाशं कुरु वर्य शृण्वताम्। यथानुकीर्तयन्ते तत् श्रेयस्कामधुजातयः शुचयः प्रातरुत्थाय दुःस्वप्नाद्युपशान्तये। इदमाह हरिः प्रीतो गजेन्द्रं कुरु सत्तम शृण्वतां सर्वभूतानां सर्वभूतमयो विभुः। श्रीभगवानुवाच ये मां त्वां च सरश्चेदं गिरिकन्दरकाननं वेत्रकीचकवेणूनां गुल्मानि सुरपादपान् शृङ्गाणि मानिधिष्ण्यानि ब्रह्मणो मे शिवस्य च क्षीरोदं मे प्रियं धाम श्वेतद्वीपं च भास्वरम्। श्रीवत्सं कौस्तुभं मालां गदां कौमोदकीं मम सुदर्शनं पाञ्चजन्यं सुपर्णं पदगेश्वरं शेषं च मत्कलां सूक्ष्मां श्रियं देवीं मदाश्रयां ब्रह्माणं नारदमृषिं भवं प्रह्लादमेव च मत्स्यकूर्मवराहाद्यैरवतारैः कृतानि मे कर्माण्यनन्तपुण्यानि सूर्यं सोमं हुताशनं प्रणवं सत्यमव्यक्तं गोविप्रान् धर्ममव्ययं दाक्षायणीर्धर्मपत्नीः सोमकश्यपयोरपि गंगां सरस्वतीं नन्दां कालिन्दीं सितवारणं ध्रुवं ब्रह्मर्षीन् सप्त पुण्यश्लोकांश्च मानवान् उत्थाया पररात्रान्ते प्रयताः सुसमाहिताः स्मरन्ति मम रूपाणि मुच्यन्ते येन सोऽखिलात्। ये मां स्तुवन्त्यनेनाङ्ग प्रतिबुध्य निशात्यये तेषां प्राणात्यये चाहं ददामि विमलां मतिं। श्रीशुक उवाच इत्यादिश्य ऋषिकेशः प्रथमाय जलजोत्तमं हर्षयन् विबुधानीक मारुरोह खगाधिपम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे गजेन्द्रमोक्षणं नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।